स्ते गणपतये त्वमेव प्रत्यक्षम् तत्त्वमसि त्वमेव केवलम् कर्तासि त्वमेव केवलम् धर्तासि त्वमेव केवलम् भक्तासि त्वमेव सर्वम् खल्विदम् ब्रह्मासि त्वं साक्षादात्मासि नित्यम् कृतम्भस्मि सत्यम् भस्मि भव ब्रह्मा अवभक्तारम् अव श्रोतारम् अवधातारम् अवधातारम् हवानोचानमवशिष्यम् अवपश्चात्तात् भव पुरस्ताद् अवोत्तरात्तात् अवदक्षिणात्तात् अभजोद्धात्तात् अभाधरात्तात् सर्वतो माम् पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वम् चिह्मयः त्वमानन्दमयस्त्वम् ब्रह्ममयः त्वम् सच्चिदानन्दाद्वितेजोषि त्वम् प्रत्यक्षम् ब्रह्मासि ज्ञानमयो ज्ञानमयोभिज्ञानमयोषि सर्वम् जगदिदम् तत्त्वजायते सर्वम् जगदितम् तत्तस्तिष्ठति सर्वम् जगदिम् त्वय गयेष्यति सर्वम् जगदिम् त्वयि प्रत्येति त्वम् भूमिना पो नो लभः त्वम् चत्वारि वाक्पदानि त्वम् गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वम् देहत्रयातीनः त्वम् दालत्रयाधीदः त्वम् मूलाधारश्चितोऽसि नित्यम् त्वम् षट्दित्रयात्मकः वां योगिणाध्यायन्ति नित्यम् त्वम् ब्रह्मास्त्वम् विष्णस्त्वम् रुद्रस्तमिन्द्रस्तमग्निस्थम् वायस्त्वम् सौर्यस्तम् चन्द्रमास्त्वम् ब्रह्म भोर्भुवस्वरो वनःस्वारपरधरः अर्धेन्दुरसितम् कालेण रुद्धम् एतत्तमनःस्वरूपम् प्रकारपोपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारस्थान्त्यरूपम् इरुन्दुरुद्धनरूपम् भादः सन्धानम् सबन्धिना सन्धिः शैषा गणेश विद्या गणकरिषिः विसृताय त्रेच्छन्दः श्रीमहागणपतिर्देवता ॐ गणपतये नमः एकदन्ताय विद्महे वर्तुण्डाय धीमहि अनन्नो दन्दिप्रचोदयात् जगन्धम् चतुर्हर्धम् पाशमम्बुजारिणम् रजम् जलदम् हस्ते विभ्राणम् मोषकध्वजम् रक्थं न मोदनम् सोत्पकर्मकम् रक्तपाससम् रक्तकन्धानुलिप्तान्तम् रक्तपुष्पैः सुबोजितम् भक्तानकम् पिणम् देवम् जगद्घारनमच्युतम् आविर्भोदम् च सग्रातो प्रकृतेः पुरुषात्परम् ये वन्धायति यो नित्यम् नमो योगिनाम्पः नमो गणपदये नमः नमस्ते नमस्तेऽस्तुलम्बोदनायै कदन्ताय विघ्नविनाशिने स्वस्ताय श्रीवर नमो नमः ये तदथकशे सर्वशे नो योतिते स ब्रह्मभूजाय कल्पते स सुखमेधते सर्वविघ्नै न बाध्यते अपञ्चमहापात्ममुच्यते सायमधेयानो दिवसकृतम् वापन्नाशयति प्रातधेयानो रात्रिकृतम् वापन्नाशयति सायं प्रातः प्रयञ्जानो पापो पापो भवति सर्वत्राधेयानोपविद्धो भवति सर्वार्थकाममोक्षम् च विन्दति इदमधर्मशेषाय न देयम् योगयुवहाधास्यति सपामीनान् भवति सहस्रावर्धनाद्येयम् काममधीरे दन्तमनेन साधयेत्